राम राम கொஞ்சம் மிஸ் ஆச்சானா எக்ஸாக்ட்டா பண்ணோம். இந்த தடவை ஃபைனா பண்ண போறோம். ஆனா எல்லாரும் கிருஷ்ணருக்கு அர்ப்பணம்னா எல்லாரும் பாவனையோட பண்ணணும். ஓகேவா? யாரும் ஆடக்கூடாது. நான் பார்த்துட்டே இருப்பேன் இங்க இருந்து. எல்லாரும் நீங்க உட்காருங்க. கண்ணை மூடுங்க. 5 தடவை தான் எக்ஸாக்ட்டா நீ பண்ணணும். அவங்க கவுண்ட் பண்ணா கரெக்டா வந்துரும். ஸ்டார்ட் பண்ணலாமா? ஓம் க்ளீம் கிருஷ்ணாய கோவிந்தாய கோபிஜன வல்லபாய ஸ்வாஹா. ஓம் க்ளீம் கிருஷ்ணாய கோவிந்தாய கோபிஜன வல்லபாய ஸ்வாஹா. ஓம் க்ளீம் கிருஷ்ணாய கோவிந்தாய கோபிஜன வல்லபாய ஸ்வாஹா. ओम श्री परमात्मने नमः। अथ श्रीमद्भगवद्गीता भक्ति योगो नाम अथ 12 अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमन्विर्द्वेष्य मव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्यैनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदत्स्व मयि बुद्धिं निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्मा परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिं न वाप्स्यसि। अथैतदप्यशब्दोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ज्ञानात् कर्मफलत्यागं त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यार्पितमनोर्बुद्धिर्यो मद्भक्तः स मे प्रियः। ओम शांति शांति शांति। नमस्ते। हरे कृष्णा। भगवद गीता 12th chapter। ओम श्री परमात्मने नमः। श्रीमद्भगवद गीता अथ 12 भक्ति योगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं
सन्नियम्येन्द्रियग्रामम् सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुमद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यतात्मवान् श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् त्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजते लोको लोकान्नो च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स मे प्रियः अनपेक्षः सुचिर्दक्षा उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभपरित्यागी भक्तिमान्यः स मे प्रियः समश्रत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमते भक्तिमान् मे प्रियो नरः ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12ोऽध्यायः। धन्यवादः। मयि बुद्धिं निवेशय निवसिष्यसि मय्येव त्वन्न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं
योगमाश्रितः सर्वकर्मफलत्यागं त्यागार्थातिरनन्तरम्। नमस्ते वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्यायः। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तसमे प्रियः। स्वयं व्यासेन क्रतितां पुराण मुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणी भगवतीमष्टादशाध्यायिनी अम्ब त्वामनुसन्ततामि भगवद्गीते भवद्वेषिणीम्। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः। धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः। मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय। मामकाश्पाण्डवश्चैव किमकुर्वत सञ्जय। श्रीभगवानुवाच अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च। निर्ममो निरहङ्कार समदुःखः सुखक्षमी। निर्ममो निरहङ्कार समदुःखः सुखक्षमी। सन्तुष्ट सततं योगी यदात्मा दृढनिश्चयः। सन्तुष्ट सततं योगी यदात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान् द्विजते लोको लोकान्नो द्विजते च यः। यस्मान् द्विजते लोको नोद्विजते च यः। हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। हर्षामर्षभयोद्वेगैर्मुक्तो यः स मे प्रियः। अनपेक्षक्षुतिर्दक्ष उदासीनो कतव्यतः। अनपेक्षक्षुतिर्दक्ष उदासीनो कतव्यतः। सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति। यो न हृष्यति न द्वेष्टि न शोक्षति न काङ्क्षति। शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समक्षत्रौ च मित्रौ च तथा मानापमानयोः। समशत्रौ च मित्रे च तथा मानापमानयोः। शीतोष्णः सुखदुःखेषु समस्सङ्गविवर्जितः। शीतोष्णसुखदुःखेषु समस्सङ्गविवर्जितः। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्। तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित्। अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमितं यथोक्तं पर्युपासते। ये तु धर्म्यामृतमितं यथोक्तं पर्युपासते। श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः। श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियः। सञ्जय उवाच यत्र योगेश्वरः कृष्णो
यत्र पार्थो धनुर्धरः यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मधिर्मम तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मधिर्मम प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतत्तुहे नमः। द्वेष्ट सर्वभूतानां मैत्रकर्म एव च निर्मनोदिदहंकार समदुःखक्षणी ब्रह्मात्मनं ब्रह्माभिः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्णसमाधिना योगी ज्ञानमभ्यासात् ज्ञानाद् विशिष्यते ज्ञानात् त्यागाश्चान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहङ्कार समदुःख सुखः क्षमी सन्तुष्टः सततं योगी यथात्मा नित्यनिश्चयः मय्यर्पितमनो बुद्धिर् यो मद्भक्तः मे प्रियः यस्मान्नो द्विजते लोको यो लोकान्नो स यः हर्षामस्योद्वेगै मुक्तो यस्य च मे प्रियः अनपेक्षः सुचिर्दक्षः उदासीनो गतो यतः सर्वारपरित्यागी यो मद्भक्तः स मे प्रियः यो न गृह्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् मे प्रियो नरः ये तु सर्वाणि कर्माणि समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिदास्तुतिर्मौली सन्तुष्टो येन केनचित् अनिकेतस्थिरमदिर् भक्तिमान् मे प्रियो नरः अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर् यो मद्भक्तः स मे प्रियः। श्री भगवानुवाच अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखः सुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर् यो मद्भक्तः स मे प्रियः यस्मान्नोद्विचते लोको लोकान्नोद्विचते च यः हर्षामर्षभयोद्वेगै मुक्तो यः स च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो तदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि यो न यशोश्चति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः समच्छत्रो च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समत्सङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर् भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं
यथोक्तपर्युपासते श्रद्धदाना मत्परमा भक्तास्तेतीव मे प्रियाः. Namaskaram. En per Pratibha from Bangalore. I am 43 years old. Shri Gurubhyo Namaha. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Dvadashodhyayah. Arjuna Uvacha. एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास् ते मे युक्ततमा मताः. ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसां. मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वन्न संशयः. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय. अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्. श्रेयो हि ज्ञानमभ्यासाज् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागस्त्यागात् शान्तिरनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः. मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः. यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः. अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः. यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः. समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः. तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः. ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तास्तेतीव मे प्रियाः. ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु
ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12ोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। श्रीगुरुभ्यो नमः। कृष्ण अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुगच्छमि सन्तुष्ट सततं योगे यतात्मा दृढनिश्चयः मय्यर्प्रथमनो भुक्तिर्यो मद्भक्तसमे प्रियः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 12ोऽध्यायः। श्रीभगवानुवाच अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तसमे प्रियः। यस्मान्नो द्विजते लोको लोकानो द्विजते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स च मे प्रियः। अनपेक्षः शुचिर्दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तसमे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः समे प्रियः। समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः। एतु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धानामत्परमां भक्तास्तेऽतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12ोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु। मेरा नाम लक्ष्य है। मैं कक्षा 6वीं में पढ़ता हूँ। मैं वृंदावन में रहता हूँ। आज मैं भगवद गीता के 12वें अध्याय के कुछ श्लोक बोलना चाहता हूँ। पहला श्लोक। एवं सतत युक्ताये भक्तस्त्वं पर्युपासते ये चापि अक्षरम् अव्यक्तं तेषां के योगविद्यमाः। दूसरा श्लोक। श्री भगवानुवाच मय्या येषि मनो मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमो मतः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्रमगचिन्त्यं च कूटस्थम् अचलं ध्रुवं सन्न्यनेन्द्रियग्रामं सर्वत्र समबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूता हिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासुतचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवाप्यवाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्त मृत्युसंसारसागरा भवामि न चिरत्पार्थ। मय्यावेशितचेतसा मय्येव मन आदस्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशय अत चित्तं समाधातुं न शक्नोषि मयि स्थिरं
अद्वस्ता सर्वभूतानां मैत्रः करुण एव च विरामो निर्यकर्याः समादुःखसुखक्षामी सन्तुषा सातानि योगी यात्यामि दृढनिश्चया मायर्पितमनोबुद्धिर्यो मद्भक्तः सामि प्रिया। ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः। अर्जुन उवाच एवं सततयुक्ताय ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेता ते मे युक्ततमा मताः। ये त्वक्षरमनिर्द्वेष्य मव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियन्नेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषाम् अहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ। मय्यावेशितचेतसा मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अथ चित्तं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्मा परमो भव यत्मदर्थमपि कर्माणि कुर्वं सिद्धिं वाप्स्यसि अथैतदप्यशब्दोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ज्ञानं विशिष्यते ध्यानात् कर्मफलत्यागं त्यागात् शान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारं समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः। मय्यार्पितमनोर्बुद्धिः यो मद्भक्तः स मे प्रियः। ॐ शान्ति शान्ति शान्ति। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः। समः शत्रौ च मित्रे च तदा मानापमानयोः शीतोष्णसुखदुःखेषु समः सङ्गविवर्जितः। तुल्यनिन्दास्तु चिन्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः। ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदाना मत्परमा भक्तास्तेति ते अतीव मे प्रियाः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः। हरिः ओम्। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे। ओम श्री कृष्णार्पणम्।
भक्तियोगः द्वादशोऽध्यायः श्री उवाच एवं सततयुक्ताये भक्त्यास्त्वां पर्युपासते येषाभ्यक्षरमभ्यक्तं तेषां के योगविद्धमाम् श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयो वेदास्ते मे युक्तमतमामताम् अव्यक्तं पर्युपासते सर्वत्र नित्यं सत्सुतन्त्रुहं संनिहं येन्द्रियकामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतेहिते रताः क्लेशोऽतिकरतस्येषा अव्यक्तासक्तसेदसाम् अव्यक्ता हि करितुद्धं देहक्ति प्रवर्त्यते ये तु सर्वाणि कर्माणि मयि सान्यस्य मत्प्रह अनन्य एवैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्रार्थ मृत्युसंसारसागर भवामि न चिरात् पार्थ मायाम् एषितचेषमाम् मायेव मन आधस्व मयि बुद्धिं निवेश निवासयिष्यसि मायेव अत ऊर्ध्वं न संशयः अत चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभयासाय ओघेन ततो मामिच्छप्तं धनञ्जय अभ्यायेशपयस्मार्थो मत्कर्म परमो भव मदर्पिकर्माणि कुर्वन् सिद्धिमवाप्यै अत्यध्यपत्यक्षोतेऽसि कर्तुं मध्योगमाश्रिता सर्वकर्मफलत्यागं ततः कुरु यत्तत्मवान् श्रेयो हि ज्ञायमभ्यास ध्यायानध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः तया गच्छतिर्नात्रम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव स निर्ममो निरहङ्कार समदुःखसुखक्षमी सन्तुष्टः स सततं योगी यत्तात्मधृतश्च च मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः
यस्मान् ओ विजिते लोको लोकानो विदजत्य च हर्षहर्मसभ्यो वेगहि मुक्तो यः स च मे प्रियः अनात् एकेशः उद्धासीनो गतव्युतः सर्वारम्भप्रियत्योगी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभा परित्यागी भक्तिमान्यः स मे प्रियः समः शत्रु च मित्रे च तथा मनापमयहो शीतोष्णसुखदुःखेषु समः संगविवर्जितः तुल्यानिन्दस्तु यन्मौने सन्तुष्टो येन केनचित् अनिकेतः स्थिर्मति भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यतोक्षं पर्युपासते श्रद्धा। जय श्री कृष्ण। श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 12 अर्जुनो उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाक्षरमव्यक्तं न तेषां के योगवित्तमाः मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धाया परयोपेतास्ते मे युक्ततमा मताः ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्तं च कूटस्थलमचलं ध्रुवम् संनियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देवभिर्व्याप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् मय्येव मन आधस्त्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽप्य समर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अथैतदप्यशक्तोऽसि कर्तुं न मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्
श्रेयो हि ज्ञानमभ्यासाच् ज्ञानाध्यानं विशिष्यते ध्यानाकर्म फलत्यागात् शान्तिरनन्तरम् अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मानो द्विजते लोको लोकानो द्विजते च यः हर्षामर्षभयोदैर्मुक्तो यः स च मे प्रियः अनपेक्ष श्रुतिर्दक्ष उदासीनो गतव्यथः सर्वारम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्टि न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समः संगविवर्जितः तुल्या निन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतं विन्दं यथोक्तं पर्युपासते श्रद्धाना मत्परमा भक्तोऽस्तीतीव मे प्रियः। ॐ तत्सिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12ोऽध्यायः। श्रीकृष्णार्पणमस्तु। जय श्री कृष्ण। ओम श्री परमात्मने नमः। तद्ध्यानं शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। ओम श्री परमात्मने नमः। अथ 12ोऽध्यायः भक्तियोगम्। अद्वेष्टो सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः समप्रियः। ओम श्री परमात्मने नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। अदत्वातसोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्य मव्यक्तं पर्युपासते
सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽतिकदरस्तेषाम् अव्यक्तासक्तश्चेतसाम् अव्यक्ता हि कदिर्दुःखम् देहवत्पिरपाप्यते। येदु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्तां मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः। अतः सिद्धिं समादातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जय। अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अतैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान्। श्रेयो हि ज्ञानमभ्यासाच् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागात् शान्त्यनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कार स्मदुःखः सुखशमी सन्तुष्टः सततं योगी यदात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। यस्मान्नोद्विजते लोको लोकान्नोद्विजते स यः हर्षामर्षभयोद्वेगैर्मुक्तो यः स मे प्रियः। अनपेक्ष सुचिर्दक्ष उदासीनो कदव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः।
समत्रौ समित्रे स तततामानप समसत्रौ समित्रे स तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिर्भक्तिमान् मे प्रियो नरः येदुधर्म्यामृतमितं यदोक्तं पर्युपासते श्रद्धादानमत्परमा भक्तास्तेतीव मे प्रियाः तत्सतति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निर्हङ्कार समदुःख सुख क्षमी सन्तुष्ट सन्ततं योगी यतात्मा दृढनिश्चयः मयार्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः। ॐ नमो भगवते वासुदेवाय। योगेशं सच्चिदानन्दं वासुदेवं ध्वजप्रियं धर्मसंस्थापकं वीर्यं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुं। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। मय्यावेश्य मनो श्रीभगवान् उवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतास्ते मे युक्ततमा मताः। ये त्वक्षरमनिर्देश्यमव्यक्तं पर्युपासते सर्वत्र गमचिन्तयं च कूटस्थमचलं ध्रुवं संयम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं वद्भिर्वाप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्। मय्येव मन आदत्स्व मयि बुद्धिं निवेशयसि मय्येव अत ऊर्ध्वं न संशयः।
अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तुं धनञ्जयः अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अत्यपि अशक्तोऽसि कर्तुं मद्योगम् अस्थिरः सर्वकर्मफलत्यागं ततः कुरु यथात्मवान् श्रेयो हि ज्ञानम् अभ्यासाच् ज्ञानात् ध्यानं विशिष्यते ध्यानात् कर्मफलत्यागश्शान्तिरनन्तरम् अद्वेषः सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मव्यक्पितममो बुद्धिर्यो मद्भक्तः स मे प्रियः यस्मान्नो द्विजिते लोको लोकानो द्विजते शयः हर्षामर्षभयोद्वेगैर्मुक्तो य स च मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् य स मे प्रियः समः शत्रौ च मित्रे च तथा मानपमानयोः शीतोष्णसुखदुःखेषु समसङ्गविवर्जितः तुल्यानिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतः स्थिरमतिर्भक्तिमान् मे प्रियो नरः ये तु धर्मामृतम् इदं यथोक्तं पर्युपासते श्रद्धाधानमत्परमा भक्तास्ते तीव मे प्रियाः ॐ योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुं Thank you for giving me this opportunity, Ji. Thank you.